श्री गुरुभ्यो नमः ओम श्री परमात्मने नमः। अत प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेताय युत्सवः मामका पांडवश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पांडवानेकं यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पांडुपुत्राणां आचार्यमहतीं च मां व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्तान् तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्रिदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य संजयनयनं हर्षं कुरुरद्धपितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तुमुलोऽभवत्। ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा व्रकोदरः। अनन्तविजयं राजा कुन्तीपुत्र युधिष्ठिरः नकुलः स देवश्च सुघोषं मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथ्वीपते सौभद्रश्च महाबाहुः शङ्कान् दद्मो पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो विनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पाण्डवः। ऋषिकेशं तदा वाक्यं विदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युता यावदेतान् निरीक्षेऽहं योद्धु कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। योत्स्यमानानवेक्षेऽहं
एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्चेतान् समयेतान् कुरूनिति। तत्रापश्य स्थितान् पार्थः पितॄनत्पितामहान् आचार्यन् मातुलान् भातॄन् पुत्रान् पौत्रान् सखींस्तथा शशुरान् सुहृदैश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परविष्टाः विषीदन्निदमब्रवीत्। अर्जुन उवाच द्रष्ट्वेमं स्वजनन् कृष्ण युत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशिष्यति। वेपतुश्च शरीरे मे रोमहर्षश्च जायते। गाण्डीवं संसृते हस्तात् त्वत्त्वक्तैव परिदह्यते। न च शक्नो अवस्थातुं भ्रमतीव च मे मनः। निमित्तानि च पश्यामि विपरीतानि केशव। न च श्रेयोनु पश्यामि हत्वा स्वजनमाहवे। न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च। किं नो राज्येन श्रीगोविन्द किं भोगैर्जीवितेन वा। एषामर्थे कांक्षितं नः राज्यं भोगान् सुखानि च। त्वयिमेव स्थिता युद्धे प्राणस्त्यक्त्वा धनानि च। आचार्यपितरपुत्रा तथैव च महापितामहाः। मातुला श्वशुरा पौत्रा शालान् सम्बन्धिनस्तथा। एतान्न हन्तुमिच्छामि कृज्ञतोऽपि मधुसूदन। अपि त्रैलोक्यराजस्य हेतो किं नो महीकृते। निहत्य धातराष्ट्रान्न का प्रीतिस्या जनार्दन। पापमेवाश्रये दास्तस्मान् हत्वैतानाततायिनः। तस्मानाहवहं सन्तुं धार्तराष्ट्रान् स्वबन्धवान्। स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। यद्यप्येते न पश्यन्ति लोभोपहत चेतसः। कुलक्षयं दोषं मित्रदोहे च पातकम्। कथं न ज्ञेयमस्माभिः पापदस्मान्निवर्तितुं। कुलक्षयकृतं दोषं प्रपश्यद्वि जनार्दन। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः। धर्मे नष्टे कुलं कृत्स्वान् कृत्स्नम् अधर्मोऽभिभवत्युत। अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः। स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः। सङ्करो नरकायैव कुलघ्नानां कुलस्य च। पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः। दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्स्याद्यन्ते जातिधर्माः। कुलधर्माश्च शाश्वताः। उत्सन्नकुलधर्माणां मनुष्याणां च जनार्दना। नरके नियतौ वासा भवतीत्यनुशुश्रमा। अतो अहो बत महत्पापं कर्तुं व्यवस्थिता वयं। यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः। धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। सञ्जय उवाच
एव मुक्ता जनसंख्ये रथोपस्थौ पाविशत् विसृज्य सचरं सचरं चापं शोक संमिग्न मानसः। ओम तत्सदिति सर्वधर्मान् परित्यज्य मामेक शरणं व्रज।